प्रविशन्तु नः इमल्लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहिभिर्तश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यम् पवित्रम् शतोद्यामगम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुनेमहे इन्द्रः सुनीते सह मा पुनातो सोमः स्वस्त्या वरुणः समेज्या यमो राजा प्रभृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छयोरावृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। सत्यज्योतिष्माग्श्च शुक्रश्चारतपाश्चाद्यग्नः एद्रञ्च अन्याद्रञ्च सद्रञ्च प्रते सद्रञ्च मेतश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्च मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः एदृक्षास एतादृक्षास ओषणः सदृक्षास प्रते सदृक्षास एताना मितासश्च सम्मेतासो न अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वतावाग्नश्च प्रघासे च सान्दपनश्च गृहमेधे च रेले च साके च अध्येषे इन्द्रं देवेर्विशो मरुतो न वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो न वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्च नो वर्त्मानो भूयासुः इमग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञसदनमावेशस्व घृतं मे मिक्षे घृतमस्य यो न घृते श्रुतो घृतं वस्य धाम अनश्वधमावाहमादयस्व स्वाहा कृतं वृषभवक्ष्यहव्यम् समुद्रादोर्मिर्मधो मां उदारदुपाज्ञ सुनासमामृतत्वमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माश्रेणुच्छस्यमानं चतुःशृङ्गो वमेद् गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वेषे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरवेति महोदेवो मर्त्याम् आविवेश
त्रिधाहितं पणिभिर्गुह्यमानङ्गवे देवासो घृतमण्डविन्दन् इन्द्रय कज्ञसूर्यय गञ्जजानवेनादे कज्ञ स्वधया निष्ठा दक्षुः एता अर्षन्ति हृद्यात् समुद्राच्छतव्रजा विपुनानावचक्षेः घृतस्य धारा अभिचाकशेमिहिरण्ययो वेतसो मध्या आसाम् सम्यक् स्रावन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशेमिहिरण्ययो वेतसो मध्या आसाम् सम्यक् स्रावन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्षन्त्योर्मयो घृतस्य मृगा एव क्षिपणो रेषमाणाः सिन्धोरिव प्रार्थनेसो घटासो वातप्रमेयः पतयन्ति यक्पाः घृतस्य धारा अरुषाणवाजे काष्ठाभिन्दन्योर्बभिः पिन्वमाणः अभिप्रावन्तसमने वयोषाः कल्याण्यस्मयमानासो अग्निम् घृतस्य धारा समिधो न सन्तताजो शानाहर्यति जातवेदाः कन्या इव वहतु मे तव ओ अञ्जन्जाना अभिचाकषे मे यत्र सोमस्व कन्या इव वहतु मे तव ओ अञ्जन्जाना अभिचाकषे मे वाजस्य नु प्रासवे मातरं महे मदेतिन्नाम वचसा करामहे यस्यामिदं विश्वं भुवनमा विवेश तस्यान्म देवः साविता धर्मा साविषक् विश्वे अद्य मरुतो विश्वा ऊते विश्वे भवन्त्वग्नय समिद्धाः विश्वे नो देवा अवसागमन्तो विश्वामस्तु द्रवेणं वाजोः अस्मे वाजो न सप्त प्रतिशश्चतस्रो वापरावताः वाजोः नो विश्वेर्देवैर्धनसाता इहावतो वाजो नो अद्य प्रसोवादिदानं वाजो देवान् ऋतुभिः कल्पयाते वाजो हिमा सर्वा वेरञ्चकार सर्वा आशा वाज पदर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयाते वाजो हिमा सर्वा वेरञ्चकार विश्वा आशा वाजपदर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषादिभिः सोऽहं भाजग्नेयमग्ने पयः पृथिव्यां पय ओषधेषु पयोधि यन्तरिक्षे पयोधोः स्वदे प्रदेशः सन्तो मह्यम् वाजश्च मे प्रसवश्च मे प्रयादिश्च मे प्रसेदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शोच मे
चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च महात्मा च मे तनुश्च मे शर्मा च मे वर्मा च मे अङ्गानि च मे स्थेनि च मे परोऽग्निषु च मे शरीराणि च मायुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्ध्यश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुहृदं च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे स्वपथ्यं च मे वृद्धं च मरुद्धश्च मे गुप्तं च मे क्लृप्त्यश्च मे मतिश्च मे यज्ञेन कल्पन्ताम् गन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शेरं च मे लयश्च मे सोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणं च मे भद्रं च मे श्लेयश्च मे पशेयश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिशवाणे च मे पोतभृच्च माधवनीयश्च मे वेदिश्च मे बाह्यश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे शयनं च मे सोषाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे प्रभु च मे पूर्णं च मे पूर्णतारं च मे कुयावं च मे क्षेदं च मे अन्नं च मे क्षुश्च मे यज्ञेन कल्पन्ताम् ह्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गावश्च मे नावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अश्माश्च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे शिखाताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपो च मे श्यामं च मे लोकं च मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवा आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्नश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम्
मित्रश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे योश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे देवतिश्च मे उपाग्निश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रवरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थि च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुततीयश्च मे नित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् ऋतश्च मे समसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे द्रावाश्च मे दिशवने च मे पूतभृश्च माधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे अङ्गुलयशक्वारयो दिशश्च मे यज्ञेन कल्पन्ताम् परतञ्च मरुतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वक्षे वे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एकाः च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे नवदश च मयेक विज्ञासदिश्च मयेक विज्ञासदिश्च मे त्रयोः विज्ञासदिश्च मे यज्ञेन कल्पन्ताम्
प्राणाय स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेरान्मित्राय यन्तासि यमानः ऊर्जे त्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रैः यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोः यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां ब्रह्म यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां स्वर्यज्ञेन कल्पतां स्तोमश्च यजुश्च रक्तसाम च बृहच्च रथन्तरं च स्वर्देवागन्मामृता अभूम प्रजापते प्रजा अभूम वेद स्वाहा यत् आकूतादित्या कूतात् समसुस्रोदिति सम् असुस्रोत् हृदा वा मनसः वा संभृतमिति संभृतं चक्षुषः वा तम् अनुप्रेति इहि सुकृतस्येति सुकृतस्य लोकं यत्र ऋषयः प्रथमजा इति प्रथमजाः ये पुराणाः एतं सधस्थेति सधास्थपरीति ते ददामि यम् आवहादित्या आवहात् शेवधिमिति शेवाधिं जातवेदा इति जाता वेदाः अन्वागन्तेत्यनु आगन्ता यज्ञपतिरिति यज्ञापतिः वः अत्र तं स्म जानीता परमे व्योमन्निति वि ओमन् जानीतात् एनं परमे व्योमन्निति वि ओमन् देवाः सधस्था इति सधास्थाः विदा रूपम् अस्य यत् आगच्छादित्या आगच्छात् पथिभिरिति पथिभिः देवयानैरिति देवयानैः इष्टापूर्ते इति इष्टापूर्ते कृणुतात् आविः अस्मै सम्प्रेति च्यवध्वम् अन्विति सम्प्रेति यात अग्ने पथः देवयानानिति देवयानान् कृणुध्वम् अस्मिन् सधस्थ इति सधास्थे अधीति उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः यजमानः च सीदता प्रस्तरेणेति प्रस्तरेण परिधिनेति परिधिना सृचा वेद्या च बर्हिषा ऋचा इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत् इष्टं यत् परादानमिति परादानं यत् दत्तं या च दक्षिणा तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् येन सहस्रं वहसि येन अग्ने सर्ववेदसमिति सर्ववेदसं तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने दक्षिणाः युक्ताः यज्ञं वहन्ति ऋत्विजः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने सुकृत इति सुकृतः पथा मधोः धाराः व्यानशुरिति वि आनशुः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत्र धाराः अनपेता इत्यनपायिताः मधोः घृतस्य च याः तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् याः ते अग्ने समिध इति समिधः यानि धामा या जिह्वा जातवेद इति जातवेदः यः अर्चिः ये ते अग्ने मेडयः ये इन्दवः तेभिः आत्मानं चिनुहि प्रजानन्निति प्रजानन् उत्सन्न यज्ञ इत्युत्सन्न यज्ञः वै एषः यत् अग्निः किं वा अह एतस्य क्रियते किं वा न यत् वै अध्वर्युः अग्नेः चिन्वन् अन्तरेतीत्यन्तः एति आत्मनः वै तत् अन्तः एति याः ते अग्ने समिध इति समिधः यानि धामा इति आह एषा वै अग्नेः
स्वयं चितिरिति स्वयं चितिः अग्निः एव तत् अग्निं छिनोति न अध्वर्युः आत्मनः अन्तः एति चतस्रः आशाः प्रेति चरन्तु अग्नयः इमं नः यज्ञं नयतु प्रजानन्निति प्राजानन् घृतं पिन्वन् अजरं सुवीरमिति सुवीरं ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीना सुवर्गायेति सुवहागाय वै एषः लोकाय उपेति धीयते यत् कूर्मः चतस्रः आशाः प्रेति चरन्तु अग्नयः इति आह दिशः एव एतेन प्रेति जानाति इमं नः यज्ञं नयतो प्रजानन्निति प्राजानन् इति आह सुवर्गस्येति सुवहागस्य लोकस्य अभिनीत्य इत्यभिनीत्यै ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीनाम् इति आह ब्रह्मणा वै देवाः सुवर्गमिति सुवहागम् लोकम् आयन् यत् ब्रह्मण्वत्येति ब्रह्मण्वत्या उपदधातीत्युपदधाति ब्रह्मणा एव तत् यजमानः सुवर्गमिति सुवहागम् लोकम् एति प्रजापतिरिति प्रजापतिः वै एतम् ज्यैष्ठ्यकाम इति ज्यैष्ठ्यकामः नीति अधत्ता ततः वै सः ज्यैष्ठ्यम् अगच्छत् यः एवं विद्वान् अग्निं छिनुते ज्यैष्ठ्यम् एव गच्छति मयि गृह्णामि अग्रे अग्निं राजः पोषाय सुप्रजा प्रजापतिरिति प्रजापतिः वै एषः यत् अग्निः तस्य प्रजा इति प्राजाः पशवः छन्दागंसि रूपं सर्वान् वर्णान् इष्टकानां कुर्यात् रूपेण एव प्रजामिति प्राजां पशून् छन्दागंसि अवेति रुन्धे अथो इति प्रजाभ्य इति प्राजाभ्यः एव एनं पशुभ्य इति पशुभ्यः छन्दोभ्य इति छन्दःभ्यः अवरुध्येत्यवरुध्य छिनुते मयि गृह्णामि अग्रे अग्निं राजः पोषाय सुप्रजास्त्वायेति सुप्रजाः त्वाय सुवीर्यायेति सुवीर्याय मयि प्रजामिति प्राजां मयि वर्चः दधामि अरिष्टाः स्याम तनुवा सुवीरा इति सुवीराः यः नः अग्निः पितरः हृत्स्विति हृतु सु अन्तः अमर्त्यः मर्त्यान् आविवेशेत्य आविवेशातम् आत्मन् परीति गृह्णीमहे वयं मा सह अस्मान् अवहायेत्यवहाय परेति गात् यत् अध्वर्युः आत्मन् अग्निम् अगृहीत्वा अग्निं छिनुयात् यः अस्य स्वः अग्निः तम् अपीति यजमानाय छिनुयात् अग्निं खलु वै पशवः अनु उपेति तिष्ठन्ते अपक्रामुका इत्यपक्रामुकाः अस्मात् पशवः स्युः मयि गृह्णामि अग्रे अग्निम् इति आह आत्मन् एव स्वम् अग्निं दाधार न अस्मात् पशवः अपेति क्रामन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृत् च आपः च अग्नेः अनाद्यम् अथ कस्मात् मृदा च अद्भिरित्यत्भिः च अग्निः क्षीयते इति यत् अद्भिरित्यत्भिः संयौतीति संयौति आपः वै सर्वाः देवताः देवताभिः एव एनं समिति सृजति यत् मृदा छिनोति इयं वै अग्निः वैश्वानरः अग्निना एव तत् अग्निं छिनोति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृदा च भिरित्यत्भिः च अग्निः क्षीयते अथ कस्मात् अग्निः उच्यते इति यत् छन्दोभिरिति छन्दःभिः छिनोति अग्नयः वै छन्दागुंसि
तस्मात् अग्निः उच्यते अथो इति इयं वै अग्निः वैश्वानरः यत् मृदा चिनोति तस्मात् अग्निः उच्यते हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति ज्योतिः वै हिरण्यं ज्योतिः एव अस्मिन् दधाति अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते यः वै अग्निं सर्वतो मुखमिति सर्वतः मुखं छिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति गायत्रीं पुरस्तात् उपेति दधाति त्रिष्टुभं दक्षिणतः जगतीं पश्चात् अनुष्टुभमित्यनुस्तुभम् उत्तरत इत्युत्तरतः पङ्क्तिं मध्ये एषः वै अग्निः सर्वतो मुख इति सर्वतः मुखः तं यः एवं विद्वान् चिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति अथो इति दिशि एव दिशं प्रेति वयति तस्मात् दिशि दिक् प्रोतेति प्रा उत प्रजापतिः अग्निम् असृजता सः अस्मात् सृष्टः प्राङ् प्रेति अद्रवत् तस्मै अश्वं प्रतीति आस्यत् सः दक्षिणा एति अवर्तत तस्मै वृष्णिं प्रतीति आस्यत् सः प्रत्यङ् एति अवर्तत तस्मै ऋषभं प्रतीति आस्यत् सः उदङ् एति अवर्तत तस्मै बस्तं प्रतीति आस्यत् सः ऊर्ध्वः अद्रवत् तस्मै पुरुषं प्रतीति आस्यत् यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति सर्वतः एव एनम् अवरुध्येत्यवरुध्या चिनुते एताः वै प्राणभृत इति प्राणभृतः चक्षुष्मतीः इष्टकाः यत् पशुशीर्षाणीति पशुशीर्षाणि यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति ताभिः एव यजमानः अमुष्मिन् लोके प्रेति अनिति अथो इति ताभिः एव अस्मै इमे लोकाः प्रेति भान्ति मृदा अभिलिप्येत्यभिलिप्य उपेति दधाति मेध्यत्वायेति मेध्यात्वाय पशुः वै एषः यत् अग्निः अन्नं पशवः एषः खलु वै अग्निः यत् पशुशीर्षाणीति पशुशीर्षाणि यं कामयेत कनीयः अस्य अन्नं स्यात् इति सन्तरामिति संतराम् तस्य पशुशीर्षाणीति पशुशीर्षाणि उपेति दध्यात् कनीयः एव अस्य अन्नं भवति यं कामयेत समावत् अस्य अन्नं स्यात् इति मध्यतः तस्य उपेति दध्यात् समावत् एव अस्य अन्नं भवति यं कामयेत भूयः अस्य अन्नं स्यात् इति अन्तेषु तस्य व्युदूह्येति वि उदूह्य उपेति दध्यात् अन्ततः एव अस्मै अन्नम् अवेति रुन्धे भूयः अस्य अन्नं भवति स्तेगान् दग्ष्ट्राभ्यां मण्डूकान् जम्भेभिः आदकां खादेन ऊर्जं सगं सूदेनेति संसूदेन अरण्यं जाम्बीलेन मृदं बर्स्वेभिः शर्कराभिः अवकाभिः शर्कराम् उत्सादेनेत्युत्सादेन जिह्वाम् अवक्रन्देनेत्यवक्रन्देन तालुं सरस्वतीं जिह्वाग्रेणेति जिह्वा अग्रेण संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोमसीय आयत् सम्भूतं भूतं
चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वन्नातपग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
वाजं हनूभ्यामिति हनूभ्याम् अपह आस्येन आदित्यान् श्मश्रुभिरिति श्मश्रुभिः उपयाममित्युपयामम् अधरेण ओष्ठेन सत् उत्तरेणेत्युत्तरेण अन्तरेण अनुकाशमित्यनुकाशम् प्रकाशेनेति प्राकाशेन बाह्यं स्तनयुत्नुं निर्बाधेनेति निःबाधेन सूर्याग्नि इति सूर्य अग्नि चक्षुर्भ्यामिति चक्षुः भ्याम् विद्युताविति विद्युतौ कनानकाभ्याम् अशनिं मस्तिष्केन बलं मज्जभिरिति मज्जाभिः कूर्मान् शफैः अच्छलाभिः कपिञ्जलान् सामकुष्ठिकाभिः जवं जङ्घाभिः अगदं जानुभ्यामिति जानुभ्याम् वीर्यं कुहाभ्याम् भयं प्रचालाभ्यामिति प्राचालाभ्याम् गुहाम् उपपक्षाभ्यामित्युपपक्षाभ्याम् अश्विनौ अगुंसाभ्याम् अदितिं शीर्ष्णा निरृतिमिति निहिरितिं निर्जाल्मकेनेति निहिजाल्मकेन शीर्ष्णा योक्त्रं गृध्राभिः युगम् आनतेनेत्यानतेन चित्तं मन्याभिः संक्रोशानिति संक्रोशान् प्राणैरिति प्राणैः प्रकाशेनेति प्राकाशेन त्वचं पराकाशेनेति पराकाशेन अन्तरां मशकान् केशैः इन्द्रं स्वपसेति सु अपसावहेन बृहस्पतिं शकुनि सादेनेति शकुनि सादेन रथम् उष्णिहाभिः मित्रावरुणाविति मित्रावरुणौ श्रोणीभ्यामिति श्रोणीभ्याम् इन्द्राग्नि इति इन्द्र अग्नि शिखण्डाभ्याम् इन्द्र बृहस्पति इति इन्द्र बृहस्पति ऊरुभ्यामित्यूरुभ्याम् इन्द्र विष्णु इति इन्द्र विष्णु अष्ठीवद्भ्यामित्यष्ठीवत्भ्याम् सवितारं पुच्छेन गन्धर्वान् शेपेन अप्सरः मुष्काभ्याम् पवमानं पायुना पवित्रं मित्याक्रमणं स्थूराभ्याम् प्रतिक्रमणमिति प्रतिक्रमणं कुष्ठा ओम यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः
सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన నిధిలోని పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవౌమా ఏలేవు లోకములు మమ్మేలవౌమా అమ్మా జయలక్ష్మి వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా
अनाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।